त्वमेव विद्याधरं त्वमेव त्वमेव सर्वं मम देव देव। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यज्ञं सकलं परस्मै नारायणायेति समर्पयामि। अच्युतं केशवं राम नारायणं कृष्णदामोदरं वासुदेवं हरि श्रीराम माधवं गोपिकावल्लभं जानकीनाथं रामचन्द्रं भजे। हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे। ॐ यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासं तेहनाकं महिमानः यत्र पूर्वे साध्या सन्ति देवाः। ॐ राजाधिराजाय प्रसयसाहिने नमो वै वैश्रवणाय कुर्महे। समे कामान् काम कामान् वयं कामेश्वरो वै श्रवणो ददातु। कुबेराय वै श्रवणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यं भोजं स्वराजं वैराजं पारमेष्ठं राज्यं महाराजमाधिपत्यमयं समन्तपर्यायी सार्वभौम आन्तादापरार्धात् पृथिवीं समुद्रपर्यन्ताया एकराळिति तदप्ये श्लोको विहितो मरुतः परिवेष्टारो मरुतसान्वसन्वे आविशतस्य कामप्रे विश्वे देवाः सभासदैति। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायण नमोस्ते। न श्री नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ॐ श्री महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ श्री शुभं भव, ॐ श्री शुभं भव, ॐ श्री शुभं भव। बोला श्री सातेरी महालसा नारायणी की चंड मुंड मर्दिनी की महिषासुर मर्दिनी की देवी श्री कुलस्वामिनी की अंबा भवानी की। सिया।